ओम गुरवे नमः। सर्वेभ्यो नमो नमः। भोः रसिकाः, अधुना अहम् एकस्मिन् मूलमराठीकाव्ये किञ्चित् परिवर्तनं कृत्वा संस्कृतानुवादितम् एतत् काव्यं श्रावयिष्यामि। एतस्य काव्यस्य शीर्षकमस्ति लघुभगिनी भ्रातरौ। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। श्वस्तनीयस्य जगत्युगाभ्यां नवाकारं च दास्यावः। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। निर्जनहताशक्षेत्राणि भविष्यन्ति रम्योद्यानानि। निर्जनहताशक्षेत्राणि भविष्यन्ति रम्योद्यानानि। कृषिक्षेत्रपुष्पफलेभ्यः नवप्रफुल्लतां दास्यावः। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। निरभ्राकाशं यास्यावः मुक्तकण्ठेन च गास्यावः। निरभ्राकाशं यास्यावः मुक्तकण्ठेन च गास्यावः। निर्मलसन्तुष्टमनसा परानन्दं नु दास्यावः। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। स्नेहेनैकत्र वत्स्यावः नवजीवनं च द्रक्ष्यावः। स्नेहेनैकत्र वत्स्यावः नवजीवनं च द्रक्ष्यावः। देशभाषा वेशभूषा जनान् अपि एकीकरिष्यावः। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। लघुभगिनी भ्रातरौ श्वः भविष्यावः बृहतौ। धन्यवादाः।